नमस्ते संभाषण संस्कृतं वार्तावाहिनी संस्कृतकार्यक्रमाय स्वागतं याहरामि। अद्यतन संस्कृतवार्ताः श्रावयितुं युष्माकं पुरतः समागतः अस्ति डॉक्टर राजेन्द्र प्रसादः। महाकौशलस्य समीक्षा योजनागोष्ठी महाकौशल प्रान्तस्य समीक्षा योजनागोष्ठी मार्च मासस्य 9-10 दिनाङ्कयोः जाबालिपुरे सम्पन्ना। अस्यां गोष्ठ्याम् अखिल भारतीय सहसंघमन्त्रिणः श्री जयप्रकाश गौतमस्य मार्गदर्शनं दिनद्वयं प्राप्तं। गोष्ठ्यां सर्वे मिलित्वा आगामि वर्षस्य कार्यक्रमाणां योजनां कृतवन्तः। वर्षेऽस्मिन् प्रान्तस्तरे कुटुम्बसम्मेलनं गुरुकुलछात्रसम्मेलनं चेति नवीनं कार्यक्रमद्वयं योजितं। गोष्ठ्याम् 8 विभागेभ्यः आगताः 40 कार्यकर्तारः उपस्थिताः आसन्। उत्तरदायित्वबोधः, कार्यपद्धतिः इत्यादिषु विषयेषु प्रान्तसंग्रहमन्त्री डॉक्टर मनोज पाण्डेयः, प्रान्तमन्त्री डॉक्टर कीर्तिकुमार त्रिपाठी इत्येतयोः मार्गदर्शनं प्राप्तम्। अक्षरभवने सम्भाषणशिबिरं फेब्रवरी मासस्य 12 दिनाङ्कतः 22 दिनाङ्कपर्यन्तं बेङ्गलूरुनगरे अक्षरभवने सम्भाषणशिबिरं प्राचलत्। 22 शिबिरार्थिनः शिबिरे भागम् अवहन्। श्रीमती स्वप्ना शिबिरमेतत् अचालयत्। समारोपकार्यक्रमे कर्नाटक दक्षिणप्रान्तस्य पत्राचारप्रमुखा श्रीमती प्रतिभा उपस्थाय अग्रिमशिक्षणाय सर्वान् बोधितवती। बेङ्गलूरुनगरे अनुवादिनी कार्यशाला मार्च मासस्य 1 दिनाङ्कतः 7 दिनाङ्कपर्यन्तं बेङ्गलूरुनगरे अक्षरभवने भारतीयभाषासमिति सन्देशप्रतिष्ठानयोः संयुक्ताश्रये अनुवादसम्बद्धा काचित् कार्यशाला प्रवृत्ता। अस्यां कार्यशालायां 30 जनाः भागं गृहीतवन्तः। डॉक्टर जनार्दन हेग्डे, डॉक्टर सचिन कठाले इत्यनयोः मार्गदर्शनेन एषा कार्यशाला सुसम्पन्ना। एतदङ्गतया अन्तर्जालमाध्यमद्वारा उपशताः जनाः कार्यं कुर्वन्तः सन्ति। तेलंगाना प्रान्तस्य समीक्षा योजनागोष्ठी 10-3-24 दिनाङ्के तेलंगाना प्रान्तस्य वार्षिकी समीक्षा योजनागोष्ठी आयोजिता आसीत्। गोष्ठ्याम् अखिल भारतीय प्रकाश प्रमुखस्य दत्तात्रेय वज्रल्ली महोदयस्य, दक्षिणमध्यक्षेत्र संघटनमन्त्रिणः नागराजवर्यस्य च मार्गदर्शनं प्राप्तं। प्रान्तोपाध्यक्षस्य श्रीमतः लक्ष्मीनाथाचार्यवर्यस्य अध्यक्षतायां प्रान्तप्रशिक्षणप्रमुखः श्रीमान् गोपालकृष्णः सभासञ्चालनं कृतवान्। आदौ गतवर्षे आयोजितानां कार्यक्रमाणाम् आयामप्रमुखैः आयामशः वृत्तकथनं कृतं। जनपदशः जनपदकार्यदर्शिभिः समीक्षा कृता। आगामिवर्षस्य वार्षिकयोजनायाः प्रान्तसम्मेलनस्य च विषये सार्थकचर्चा अभवत्। 12 जनपदेभ्यः आगताः 35 कार्यकर्तारः गोष्ठ्यां भागं स्वीकृतवन्तः। प्रान्तप्रचारप्रमुखः आनन्दकुमारवर्यः जालस्थानस्य उपयोगविषये उत्तमान् परामर्शान् दत्तवान्। अद्यतनवार्ताः अत्रैव समाप्तिं गच्छन्ति। पुनः श्वः नूतनवार्ताभिः सह मेलिष्यामः। तावत्पर्यन्तं सर्वेषां मङ्गलं भवतु। धन्यवादः। नमस्ते।